प्रयन्सुवः यत्ते देवी निरुतिरापबन्धदामग्रीवास्वजर्त्यम् इदन्ते तद्विश्याम्यायुषो न मद्या तथा जीवः पितमद्य प्रमुक्तः केतन् कृन्वन्न केतवे पेशो मर्या अपेशसे समषद्विरजायथाः ब्रह्मा देवानां पदवी कवीनां ऋषिर्विप्राणां महिषो मृगाणां शेनागृद्रानागस्वदितिर्वनानागं सोमः पवित्रमत्येतिरेभन् सचित्रचित्रं चिरन्तमस्मै चित्रक्षत्रचित्रतमं वयोधां चन्द्रं रयिं परवीरं बृहन्तं चन्द्रचन्द्राभिर्गुणते युवस्व ओम अपैतु मृत्युरमृतन्न आगन्वैवस्वतो न अभयं कृणोतु पर्णं वनस्पतेरिवाभिनश्येयतागं रयिः सजतान्नश्य चेपतिः परं मृत्यो अनुपरे हि पन्थां यस्ते स्व इतरो देवयानात् चक्षुष्मते शृण्वते ते ब्रवीमिमानः प्रजागं रीरिषमोतवीरान् वातं प्राणं मनसान्वारभामहे प्रजापतयो भुवनस्य गोपाः स न मृत्याश्रायतां पात्वगं हसजोग्जेवाजरामशेमहे अमुत्रभूयाददयद्यमस्य बृहस्पते अभिशस्तेरमुञ्चः प्रत्योहता मृत्युमस्मिन् हरिगं हरन्तमनुयन्ति देवा विश्वस्येषानं वृषभं मतीनां ब्रह्मस्वरूपमनुमेदमागादयनं मा विवधीर्विक्रमस्व शल्कैरग्निमिन्धान उभौ लोकौ सनेमहम् उभयोर्लोकयोरुद्वादिमृत्युं तराम्यहं माच्छिदो मृत्यो मावधीर्मा मे बलं विवृहो मा प्रमोषेः प्रजां मा मे रीरिष आयुरुग्ररुचक्षसन्त्वा हविषा विधेम मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वदेः पितरं मोतमातरं प्रियामानस्तनवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषमानो अश्वेषु रीरिषः वीरान् मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहमस्तन्नो अस्तु वयज्ञस्यावपतयोरयीनाम् एकमिषे विष्णुस्त्वान्वेतो लक्ष्मीशो भुवनत्रये निवसतो देवान् मनुष्योरगान् संस्थातुं करुणानिधे करुणया मार्ताण्डवं शेययो कौसल्यानि जगर्भसम्भवृते जन्मन्यसाधारणे जातः श्रीरघुनायकस्य जननं देयादिदं मङ्गलं सुलग्ना सावधाना सुमुहूर्ता सावधाना श्रीलक्ष्मी नारायण ध्यान सावधाना वैदेहे वदनाभिलाषणयुतं कामं सकामं कृतम् विख्यातं भुवनत्रये हरधनुर्भग्नीकृतं लीलया विश्वामित्रपराशरादिमुनिभिः सत्सन्निधानाञ्चितं सीताराघवयोर्विवाहसमये देयादिदं मङ्गलं सुलग्ना सावधाना सुमुहूर्ता